पूर्वतन सप्ताह अस्माकं गृहपाठः आसीत् बालसुंदरकांडः। बालसुंदरकांडम् इति कथायाः कथा इदानीं लिखिता अस्ति, वर्तमानकाले सन्ति सर्वाणि क्रियापदानि, तेषां भूतकाले परिवर्तनं करोतु। भूतकाले इत्युक्ते तवत् रूपम् उपयुज्य, यथा गतवान् इत्यादीनि सन्ति। तस्मिन् मया लिखितमासीत् सूचनापत्रे, इत्युक्ते ईमेल् मध्ये, यत्र भवति इति अस्ति तत्र अभवत् इति लिखतु इति। इति पूर्वस्मिन् सप्ताहे चर्चा न अभवत्, चर्चा न जाता। चर्चा इत्युक्ते भवति भवति इत्यस्य सन्दर्भे, भवति इति क्रियापदस्य भूतकालरूपं कथं भवति इति। अत्र कोष्ठकः अस्ति क्रियापदावलिः, अत्र किम् अस्ति लोट् अत्र पठतु इति कुत्रचित् भूतकालः, भूतकालः अत्र पठितवान्, पठितवन्तः, पठितवती इति इति उपरि दर्शितमस्ति भूतकालविकल्परूपमिति। विकल्परूपम् इत्युक्ते वस्तुतः भूतकाल यदुच्यते क्रियापदरूपं, तत्तु यदत्र अस्ति अत्रापि दर्शितमस्ति अपठत्, अत वर्तमानकाले पठति इति रूपं भवति। पठधातुः अस्ति, पठ पठति इत्युक्ते पठनं करोति। पठति इत्यस्य वर्तमानकालरूपम् अस्ति क्रियापदस्य, तस्य एव भूतकालरूपं भवति अपठत् इति। अपठत् तत्र पठ इति यदस्ति तत्र पूर्वं, तस्य पूर्वं अ इति योजनीयम्, अकारस्य योजनं करणीयम्, अनन्तरं ति इति निष्कास्य त इति रूप त इति तस्य तत्र योजनं करणीयम्। तत्र किं भवति अपठत् इति रूपं भवति भूतकाले। सो दिस् एक्चुलि मीन्स् अपठत् मीन्स् हि रेड्, दिस् इस् द एक्चुअल् भूतकालरूपम्। अपठत् मीन्स् हि रेड्, पठति मीन्स् हि रीड्स् आर् हि इस् रीडिङ्ग्, अपठत् मीन्स् हि रेड् अ बुक्, सः पुस्तकम् अपठत्, हि रेड् अ बुक्। सिमिलर्ली देर् आर् अदर् फार्म्स् विच् आर् शोन् हियर्, अन्यानि रूपाणि अपि दर्शितानि सन्ति। अत्र मध्यमपुरुषे किं रूपमस्ति, उत्तमपुरुषे किं रूपमस्ति, उत्तमपुरुषे भूतकालरूपमस्ति अहम् अपठम्, मीन्स् ऐ रेड् ऐ रेड् अहं पुस्तकम् अपठम्, ऐ रेड् अ बुक्। So this can be, these also can be used. However, if somebody wants to pursue this, that's fine. But right now, as per our course material, what we are looking at is the Kridanta Rupa of Bhutakala. Bhutakala Artha Eva, but it's like a slightly different, like as we saw before. It is past participle like kind of thing, tavatu, like gatavan, aham gatavan. So purvasmin saptahe suresha mahodaya prashnavan, kimiti tasya asti iti padasya prayogam kartum shakyate vana iti, yeah, asti iti athva kriya padasya prayogahatra gatavan iti तु एड्जेक्टिव् अस्ति, विशेषणम् अस्ति, एतद् गतवान् गतवती इति विशेषणरूपम् अस्ति, इति भूतकालरूपम् एव परन्तु विशेषणरूपम् इति वयं सर्वं अस्माभिः सर्वं चर्चितमस्ति पूर्वं। गतवान् इत्युक्ते कः, किं भवति तस्य अर्थः, अहं गतवान् अस्मि इति अपि प्रयोगः भवितुं शक्यते। अनन्तरम् अहं गतवान् आसम्, I was the one who had gone, or aham gatavan asmi, I am the one who has gone.
सो लाइक दैट वी कैन यूज और सह गतवान अस्ति सह गतवान आसीत और सह गतवान भवति सो लाइक दैट ऑल्सो भविष्यति सह गतवान भविष्यति सो दैट ऑल्सो वी कैन यूज दैट मीन्स इफ वी यूज अस्ति इन द आफ्टर दिस कृदंत भूत काल रूपम इफ यू यूज अस्ति आसीत और भविष्यति सो दोज विल चेंज द द द व्हाट द द दैट विल चेंज द रिलेशनशिप ऑफ दिस एडजेक्टिव और द तवतु रूपम विथ रिस्पेक्ट टू द द अस्ति आसीत और भविष्यति सो इफ यू जस्ट यूज गतवान यू कैन जस्ट अज्यूम दैट देयर इज अस्ति एंड दिस गतवान अस्ति मीन्स ही हैज गॉन सो यू कैन अज्यूम दैट बट नाउ व्हाट डज दिस मीन दिस विशेषण रूपम यदस्ति सो दैट इज विथ रिस्पेक्ट टू द एक्चुअल क्रियापदम व्हिच इज गोइंग टू कम हियर सो विथ रिस्पेक्ट टू व्हाट इज द काल अस्य क्रियापदस्य कालः कः अस्ति इति विचिन्त्य एव अस्य अर्थः भवति अस्य गतवान् पदस्य अथवा गतवती पदस्य अर्थः अर्थ इत्युक्ते कालः सापेक्षम् रिलेटिव् इट् ईस् वित् रेस्पेक्ट् टु द एक्चुवल् क्रियापदं हियर् क्रियापदस्य कालः अस्ति इति क्रियापदस्य कालः अस्ति वर्तमानकालः सो गतवान् अस्ति मीन्स् वाट् He has gone. So now if you change it to asit, so that means gatavan asit. In the past he had gone. And gatavan bhavishyati, because bhavishyati is a bhavishyatkala rupam, future tense. So gatavan bhavishyati means in the future he will be gone. So with respect to the actual kriyapadam, so these things will change. And the entire meaning will change. द तव तु रूपस्य पदस्य सम्बन्धः अस्ति क्रियापदस्य क्रियापदेन सह सम्बन्धः हाउएवर फॉर जस्ट फॉर द स्टार्टर्स फॉर द बिगिनिंग इन द बिगिनिंग स्टेज वी कैन यूज गतवान् सो विथ दिस अस्माकं गृहपाठः आसीत् पूर्वस्मिन् सप्ताहे गृहपाठः एषः इमिति सुन्दरकाण्डसङ्क्षेपकथा या अस्ति तस्य क्रियापदानि सन्ति तत्र भूतकाले परिवर्तनं करोतु ओके अस्तु जागृतभगिनी पठतु कृपया धन्यवादः वायुपुत्रः मारुतिः विशालं समुद्रं लङ्घितवान् इट्स् द सेम् एज् स्थापयति और् सूचयति अस्य अत्र केचन जनाः लिखितवन्तः यत् लङ्घितवान् यथा लङ्घितवान् सो लङ्घयति दिस् इस् लैक् सूचयति जागृतभगिनी इदानीं वदति किं वदति सा सूचयति यथा सूचयति पदमस्ति क्रियापदमस्ति सूचयति पदस्य भूतकालरूपं किम् अस्ति तत्र कोष्ठके सूचितवान् सूचयितवान् कुत्र अस्ति महोदय सूचितवान् सूच अस्मि अत्र नास्ति किमस्ति स्थापयति अस्ति न सूच अपि अस्ति सूच सूचयति 42 सूचयति किमस्ति सूचितवान् तत्र समस्या का अस्ति कोष्टकस्य
दर्शनम न भवति किमिति मम प्रश्नः। सो कोष्टकस्य उपयोगं करोतु, कोष्टकस्य प्रयोगः प्रयोजनं भवेत्, केवलं तस्य ऊहा न भवतु। ऊहा इत्युक्ते केवलं गेस् गेस् वर्क्। सो या देर विल बी सम कन्फ्यूजन आल्सो बिकॉज लङ्घयति, वेन् यू से लङ्घयति इट् मे बी कन्फ्यूजिङ्ग् लैक् वेदर् द लङ्घय इट् सेल्फ् इस् अ पार्ट् आफ् द the kriyapadam langhaya or only langha is the part of the kriyapadam, that could be the confusion. Then whether it is langhitavan or langhitavan will be the question, right? But generally if there is a ya in between, ya in between, so then generally most of the times the forms will be like this, like in the आज्ञा प्रार्थना इट विल बी लाइक सूचयतु, य विल नॉट गो एंड य विल नॉट गो इन द एक्चुअल क्रियापदम्स इन वर्तमान काल और आज्ञा प्रार्थना और इन द एक्चुअल भूत काल ऑल्सो विच वी आर नॉट सीइंग नाउ बट इन दोज वर्तमान काल बट एटलीस्ट व्हाट वी हैव स्टडीड इन वर्तमान काल एज वेल एज दिस आज्ञा प्रार्थना रूप लाइक भवतु पठतु इन दोज ऑल्सो Yakara, the ya letter in between will stay there, right? For example, here preshayatu, pujayatu, so this is there, like in vartamana kala rupamasti, pujayati, preshayati, prakshalayati, sthapayati, suchayati, avhayati. So, see, this is the thing, like avhayati, that is not the yakara there, that does not belong to the same group as this. Sthapayati prakshalayati, so avayati is a different case. So that is what I was talking before. If avhayati langhayati is like avhayati, where ya is part of that the kriyapadam itself, then there will be a question whether there will be ya remains there or not. So here suchitavan, so anyway, so in the suchitavan, prakshalitavan, so as you see here, preshitavan, so here the ya in between goes away when we are using this krudanta bhuta kala form. Okay. Any question here? Yes, sir. Lankaitavan, that means is crossed, samudram crossed? Yes. Yeah. What is the meaning of Langhitavan? Yeah, crossed only, crossed. Langhitavan, not Langhitavan. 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 Yeah. Samudram Langhitavan means Samudram crossed to Lanka? No, Lanka. Lanka is a different word. Sri Lanka, Samudram crossed to Sri Lanka. It's not like that. No, no, Langha. Langha is not Lanka. Langhayati. Langhayati means crosses, just crosses. Crosses. Okay, yeah. Okay. Aham setum langhayami. Setum. Aham or aham nadim langhayami. Means I cross the river. Yeah. Lanka is not in the picture, you know. Just langhayati is a different kriyapadam. So, if you want to say Marutihi Samudram Langhayitva Lankam Gatavan, okay? That Lanka is a different word. Marutihi Samudram Langhayitva Lankanagaram Praptavan. अस्तु जागृति भगिनी अग्रे सः लंका नगरं प्रविष्टवान् सो इन द टेबल देयर इज अ विष्टि भूतकाल रूप इज विष्टवान् एंड प्र इज द उपसर्ग सो इट्स प्रविष्टवान् बिकम्स प्रविष्टवान्
यावच्छक्यं यदि शक्यं संस्कृते भाषणं करोतु पश्यामि किं सुलभमस्ति यदा इदानीं भवत्या उक्तं यत् लङ्कानगरं प्रविष्टवान् इति कोष्टके शब्दः अस्ति अग्रे सः माता सीता कुत्र इति चिन्तितवान् in the dhatu kosa there is a pp form is chintatah so it becomes chintitvan ato yatha sucha suchayati koshtake api asti suchayati iti tathaiva chintayati iti vartamana kala rupam so suchayati iti kriya padasya bhuta kala rupam bhavati suchitavan tatha eva chintayati yadasti chintitavan bhavati ओके सः नगरे सर्वत्र जानकीम् अन्विष्टवान् सः रावणस्य भवनस्य अन्तः गतवान् तत्र अपि सीतायाः दर्शनं न अभवत् हा इदानीं भवति कोष्ठके किं दत्तमस्ति भवति यत्र कुत्र अस्ति पश्यतु उपरि अस्ति भू आवलिसङ्ख्या अष्ट अत्र भवति इति क्रियापदमस्ति वर्तमानकाले भवति तत्र रुदन्तरूपं दत्तमस्ति भूतवान् इति एकवचने अनन्तरं भूतवन्तः बहुवचने भूतवती परन्तु भूतवान् भूतवन्तः इति प्रायेण प्रयोगे न श्रूयते प्रयोगे इत्युक्ते सामान्यप्रयोगे जनसामान्यं तत्तु दोषः न दोषः इति नास्ति परन्तु भूतवान् इति प्रयोगः न श्रूयते तस्य स्थाने भूतवान् इति तस्य स्थाने किं करोतु अभवत् यथा अपठत् आसीत् अस्माकं तत्र कुत्र अपठत् आसीत् तथा अभवत् एव भवति भू इति भवति यदस्ति क्रियापद वर्तमानकालरूपं तस्य तथैव यथा पठति तस्य अपठत् इति अभवत् अपठत् इति अत्र रूपम् अस्ति तथैव अ इति पूर्वं योजयतु अनन्तरं त्रि इति निष्कास्य त इति योजयतु अभवत् इति भवति प्रथमपुरुष एकवचनरूपं सः अभवत् तत् अभवत् सा अभवत् इति रूपाणि भवन्ति इति सामान्य सम्भाषणे अथवा प्रयोगः भवति भूतवान् इति न श्रूयते सामान्यतः अभवत् इति अथ तथैव बहुवचनमस्ति चेत् अभवन् सो ते अभवन् बालकाः अभवन् इति रूपाणि भवन्ति अत्र अभवन् तथैव उत्तमपुरुष अहम् अस्ति चेत् किं भवति अभवम् उदाहरणार्थम् अहं सन्तुष्टः अभवन् वयं सन्तुष्टः बिकास् वयम् इति बहुवचनं सन्तुष्टाः अभवाम इति बहुवचनरूपम् अभवाम इति केवलं भूधातोः विषये एव एतादृशानि प्रयोगानि एतादृशाः प्रयोगाः भवन्ति भूधातुविषये एव यत्र भू इति अस्ति अन्यत्र अपि एवं कर्तुं शक्यते यथा भट पठत् परन्तु सामान्यतः कुत्र सामान्यतः इत्युक्ते भूतकालविकल्परूपमपि कर्तुं शक्यते अत्र मिलितवान् इति वान् वान् वति
प्लस अभवत इज आई रिटन न अभवत सम्यक सम्यक अस्ति ओके ओके लेट्स अ संधि इट इज सर इट्स इट्स देयर इज अ संधि न प्लस अभवत यथा नास्ति अस्ति तथा न अभवत नास्ति नास्ति न अभवत न अभवत ओके ओके मारुतिः नगरस्य बहिः अशोकवाटिकां प्राप्तवान् प्राप्तवान् वाटिकायां वृक्षस्य अधः दुःखितां सीतां दृष्टवान् सः मधुरया वाण्या रामस्य कथां गीतवान् देवी सीता आनन्दिता अभवत् अत्र पश्यतु महोदय आई हैव अ क्वेश्चन फॉर स्त्रीलिंग एंड पुल्लिंग अभवत् गोज सेम थिंग तदेव इदानीं वक्तुम् इच्छामि तदेव सो यथा भवति वर्तमानकाले भवति भवतः पठति पठतः तत्र लिङ्गसम्बन्धः नास्ति तत्र लिङ्गस्य चिन्ता न भवति परं तथैव अपठत् अभवत् तत्रापि लिङ्गचिन्ता नास्ति लिङ्गविषयः नास्ति स्त्रीलिङ्गं भवतु वा पुल्लिङ्गं भवतु नपुंसकलिङ्गं भवतु तत्र अभवत् क्रियापदरूपाणि समानानि भवन्ति परन्तु यत्र गीतवान् यथा कृदन्तरूपं भवति तत्र विशेषणं भवति विशेषणम् अस्ति इति कृत्वा लिङ्गभेदः भवति तत्र स्त्रीलिङ्गे पुल्लिङ्गे नपुंसकेपि भवति वर्तमानकालरूपं क्रियापदरूपम् अस्ति अभवत् इति अस्ति तत्र लिङ्गभेदः नास्ति सर्वेषु लिङ्गेषु समानरूपाणि मारुतिः देव्यै सीतायै रामस्य अङ्गुलीयकं दत्तवान् सीता मारुतये केशाभरणं दत्तवती अत्र धातुकोषे देयर इज अ पीपी फॉर्म दत्तः सो इट बिकम्स दत्तवती अत्र एतत् किञ्चित् विशेषक्रियापदमस्ति यच्छति इति यच्छति धातुः नास्ति तत्र धातुकोषे यदि पश्यामश्चेत् यच्छ इति धातुः न अस्ति अत्र यच्छति अस्य अर्थः कः अत्र अर्थः सीतामारुतये केशाभरणं यच्छति अर्थः कः इट्स् लैक् ददाति ददाति अस्य धातुः अस्ति दा इत्येव धातुः अस्ति धातुकोषे यदि पश्यामः दा इति दा दाण् इति मूलधातुः अस्ति दाण् तस्य ददाति अस्यापि दा धातुः दा एव अस्य यच्छति अस्यापि धातुः इत्युक्ते मूलपदं दा एव परन्तु एषः धातुः भिन्नधातुः अस्ति एषः धातुः भिन्नधातुः अस्ति दे आर् डिफ्रेण्ट् धातुस् इन् द धातुकोश सो दिस् वन् कम्स् इन् अ डिफ्रेण्ट् ग्रुप् आफ् क्रियापदास् एण्ड् दिस् कम्स् इन् अ डिफ्रेण्ट् ग्रुप् बट् एनिवे सो दे बोत् इन् द वर्तमानकालरूपं यच्छति इति भवति अस्य वर्तमानकालरूपं ददाति इति भवति परन्तु बहूनि रूपाणि समानानि सन्ति यथा भविष्यत्कालरूपाणि आफ् दिस् धातु भविष्यत्कालरूपाणि अस्य धातोः समानानि भवन्ति तत्र परन्तु तथैव कृदन्तभूतकालरूपमपि ददाति अस्य पदस्य कृदन्तभूतकालरूपं दत्तवान् तथैव यच्छति अस्य क्रियापदस्य भूतकालरूपमपि कृदन्तभूतकालरूपमपि दत्तवान् एव समानरूपम् अनन्तरं मारुतिः रावणस्य पुत्रम् अक्षकुमारं मारितवान् मारितवान् रावणस्य अन्यः पुत्रः मेघनादः ब्रह्मास्त्रेण मारुतेः बन्धनं कृतवान्
रावणः मारुतेः पुच्छं ज्वालितवान्. It's the same thing as the yati, लंगयति. सः लंका नगरात् रामस्य समीपं गतवान्. सः रामाय सीतायाः केशाभरणं दत्तवान्. भक्तश्रेष्ठः मारुतिः प्रभुं रामं नतवान्. There is a namati, the PP form is natah, so it becomes natvan. Namati dhatu, dhatu sulabha dhatu asti, katinam nasti. Nama, nama iti dhatu kosha pashyat, atra asmakam koshtake nasti, nama iti, namati. Nama iti dhatu kosha pashyat, dhatu kosha nama iti pashyat, atra PP form avati nata, nata. नत इति तत्र किम् नतवान् इति भवति. नतवान् नतवती. आई थिंक भगव भगिनी हैव्स लेफ्ट आउट वन सेंटेंस. व्हिच वन? मारुतिः तेन एव अग्नेन सर्वे नगरं ज्वालयितवान्. ओ इज इट? या या या. ओके, थैंक यू. धन्यवाद महोदय. अस्तु. सर वन क्वेश्चन. द लास्ट सेंटेंस भक्त श्रेष्ठ मारुति प्रभु रामं नमति. भक्तश्रेष्ठ मारुतिः प्रभुं रामं नमति. नमति. दिस सेंटेंस आई हैव केप्ट लाइक दैट ओनली बिकॉज ऑलवेज हनुमान विल डू नमस्कार प्रणाम टू राम लाइक दैट. इट इज यूनिवर्सल ट्रूथ लाइक दैट. ओके. आई पुट लाइक दैट बिकॉज आई कुडंट फाइंड दैट नमति इक्विवेलेंट इन धातुकोश. No, that's sir, that's why it's on page 99 in Dhatu Kosha. Page 99. Yeah. So Namat. Mahode Anamati Anamat Nasti. I put Anamat. Anamat is okay. Anamat is the actual Bhutakala Rupam. Oh. But Krudanta Bhutakala Rupam asti Natavan. Like Abhavat, it becomes Anamat. And how do you know when to use anamat versus jagruti bhagini? What did you say? I forgot to. Dhatu kosha. Natvan. Natvan. Nata. Oh. Natvan. Natvan. So Mahode, how do you know to use natvan instead of anamat? This we have been discussing for more than a week now. Oh, is it the Kridanta Vali? Is it how you? Yeah. Okay. Just confirming. Dhanyavada. Kridanta Rupam. That is clear, right? Is there any question on that? No. It's good. No? Sir, here that ma sound has not there. Which one? Ma sound is not there. It is silent. Which ma? Ma is not. Actually, I written Namitavan. No, not Namitavan. Natavan. Natavan. So, ma sound is not there. Yeah, ma is not there. Okay. Mahode Jwala Yati. What happens to the Vartaman Kala for Jwala Yati? Yatha Langhayati. Langhayati Padamastu. तथैव समान. लङ्घयति किं भवति भगिनी? लङ्घितवान्. ज्वालयति किं भवति? लङ्घितवान्. ज्वालितवान्. ज्वालितवान्.
थैंक यू. संध्या भगिनी, आर यू श्योर? यस महोदय, आई अंडरस्टैंड. So somebody else can explain, like when to use natavan, when to use namat, anamat. You will explain. Nageshwar Mode, Sudhir Mode. Let's go to Suresh Mohde. Suresh Mohde. Yes, sir. Prashna asti kada kada, you know kada, right? Kada means when. Kada anamat iti prayogaha karaniyaha. Anamat. Anamat iti rupam asti. Namati iti padasya. Namati iti kriya vartamana kala rupam. Tasya bhuta kala rupam bhavati anamat. तस्यैव कृदन्त भूतकाल रूपमस्ति नतवान्. राइट. सो प्रश्न अस्ति कदा अनमत् इति प्रयोगः करणीयः, कदा नतवान् इति प्रयोगः करणीयः. भेदः कः, अर्थभेदः? When we are using past tense, only purely past tense, sentence in past tense, anamat will be used. When we are continuing the past tense with something else, natavan will be used. Sorry, Mahodaya, I am speaking in English. I am unable to start in Sanskrit immediately. That's why, to make others understand my this thing, I am telling in English. No, no, others will. I am able to understand. I am able to understand very clearly. If you can talk. I am unable to start. I am unable to start immediately, so I don't like to waste time. That's why. Okay. I will take some more time to start. Astu astu. Chinta nastu. Namaskar. Anamat, anamat, huh. So yeah, so it's a vivaranam samichinam asti. Suresh Mohde, I didn't fully understand. Kim, prashna to uttaram? Prashna. No, I didn't understand the word when we use this. नमति पदस्य अर्थः कः? नमति नमति मीन्स टु गो, टु गो, टु बो, टु बो, नमति नमस्कारं करोति, नमस्करोति इति, नमस्करोति, नमति. इदानीं तस्य भूतकालरूपाणि रूपे द्वे, भूतकालरूपद्वयम् अस्ति. एकं रूपम् अस्ति अनमत्, द्वितीयं रूपं भूतकालरूपम् अस्ति नतवान् इति. तस्य भेदः कः, मीन्स् वाट् इस् द डिफरेन्स् अण्ड् वेन् टु यूस् अनमत्, वेन् टु यूस् नतवान्. गतसप्ताहे Natavan is a like continuous, and Anamat is a posture kind of a thing. No, last time, last week you explained it very well, right? When we are discussing. Yeah, in that context, one is, in the active, have already done, or in the state of having done. Yeah, yeah. So udaharanam vadatu. Udaharanam kim? Bhakta Shrestha Marutihi Ramam Anamat. So Angla Bhashayam vadatu, Tato Hindi Bhashayam vadatu.
तस्य अर्थः कः अनमत अनमत मीन्स ही हैज मोर नो दैट इज अदर वे अनमत मीन्स ही बोर्ड Natavan meant, I think, he is in a state of having bone. Yeah. So he. So Anamat is. He is in the state of having bored is Natavan. Anamat is he bored. He just bored. Oh, that's So when we use only Natavan, so if we say Bhakta Shrestha Maruti Prabhum Ramam Natavan, we can assume Natavan Abhavat. So it means he Natavan Abhavat. He became the one who bored. So which actually means he bored, right? Bhakta Shrestha Maruti Prabhum Ramam Natavan Abhavat. So that way. Conveys the similar meaning. Lakshmikanta Mahoday. Vakyani Santi Chet Vadati Kripaya. पंचवाक्यानि सुधीर महोदय यस महोदय वाक्यानि भवतः वाक्यानि वदतु पंचवाक्यानि वर्तमान काल सागरे अधः शीतलं जलं वहति पुनः वदतु किञ्चित् उच्चैः सागरे अधः शीतलं जलं वहति सागरे अधः शीतलं जलं वहति उत्तमवाक्यम् अत्र केवलं सागरे जलः इति तत्र सागरे अधः सो पूर्वं वयं पठितवन्तः किं सागरे जलं सागरे अधः यत्र अधः उपरि पुरतः पृष्ठतः इति सन्ति पदानि तत्र षष्ठीविभक्तिः भवतु षष्ठीविभक्तिप्रयोगः भवति यथा सागरस्य अधः नाट् सागरे अधः सागरस्य अधः अधः नास्ति अधः इति पदं नास्ति चेत् केवलं सागरे इति प्रयोगः भवति सागरे शीतलं जलम् अस्ति ओके बट् अधः पदम् अस्ति चेत् अधः इति पदम् अस्ति चेत् सागरस्य अधः गुड् नेक्स्ट् वन् सञ्जीवः महोदय सर्वे छात्राः संस्कृतं शिक्षयति सञ्जीवः महोदयः सर्वे छात्राः संस्कृतं शिक्षयति संस्कृतं शिक्षयति अत्र सर्वे छात्राः इस् इन् प्रथमा विभक्ति रैट् सो वेन् इट् इस् प्रथमा विभक्ति तस्य अर्थः कः सः एव प्रथमा विभक्तिपदं यदस्ति सः एव कार्यं करोति शिक्षणकार्यं सः एव करोति इदानीं सञ्जीवमहोदय इति एक सर्व प्रथमविभक्तिरूपम् अस्ति रैट् सो सर्वे छात्राः शुड् बि इन् द्वितीयविभक्ति बिकास् दे आर् बीङ्ग् टाट् शिक्षयति टाट् सो
किम शिक्षयति संस्कृतम शिक्षयति अगेन अगेन किम और कान बिकॉज शिक्षण इज अ टीचिंग सो व्हाट एंड टू हूम इज विल ऑल्सो बी इन द द्वितीय विभक्ति ओके ओके सो छात्राः पदस्य द्वितीय विभक्ति किम छात्रान् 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 लाइक रामान छात्रान शिक्षयति सर्व पदम दैट इज अ लिटिल बिट डिफरेंट बट बट इन द्वितीय इट बिकम सेम सर्वान सर्वान छात्रान संस्कृतम शिक्षयति ओके नेक्स्ट शिक्षकः विद्यालयं कक्षे दृष्टवान् सर्वे छात्राः उत्तिष्ठन्ति शिक्षकः विद्यालयं कक्षे दृष्टवान् सर्वे छात्राः उत्तिष्ठन्ति शिक्षकः के उत्तिष्ठन्ति बालका छात्रा उत्तिष्ठन्ति किं दृष्ट्वा उत्तिष्ठन्ति शिक्षकः विद्यालयं कक्षे नाट् शिक्षकः किं दृष्ट्वा विभक्ति किं भवेत् विभक्तिरूपं किं दृष्ट्वा छात्रा इति प्रथमा विभक्ति अस्ति सो ऑल द वर्ड्स शुड नॉट बी इन द सेम विभक्ति राइट इन अ सेंटेंस सो when you are saying chhatraha is already in the prathama vibhakti chhatraha uttishthanti so kim drishtva kim when we ask kim that will be in dvitiya kim drishtva chhatraha shikshak no shikshakah drishtvan no shikshakam drishtva right so okay so can we say I mean no I'm not getting are you saying drishtavan or drishtva no what I mean to say is that when the shikshak or teacher enters the classroom all the students stood up yeah so that is the meaning I want to convey chhatraha uttishtanti so shikshakah vidyalayam kakshe दृष्टवान् सो वेन् एण्टर्स् सो वेन् एण्टर्स् ऐ यूस् अ वर्ड् विष्टवान् विष्टवान् या विष्टवान् ओ विष्ट ओके या विष्टवान् एण्टर्स् द क्लास् रूम् अत्र अत्र वाक्यद्वयमस्ति प्रथमं वाक्यमस्ति शिक्षकः कक्षायां विष्टवान् or pravishtavan okay only we use pravishtavan vishta is also okay or okay. we usually use pravesha pravishtavan shikshakah okay. kakshayam shalayah kakshayam pravishtavan or not kakshayam what should be the word here kakshayam no kim sandhya bagini आम महोदय शिक्षकः सुधीर महोदय पुनः वदतु शिक्षकः विद्यालयं कक्षे विष्टवान् सर्वे छात्राः उत्तिष्ठन्तु न एक प्रथमं वाक्यमेव वदतु आदौ शिक्षकः विद्यालयं कक्षे विष्टवान् प्रविष्टवान् प्रविष्टवान् शिक्षकः विद्या पुनः वदतु विद्यालयं कक्षे शिक्षकः विद्यालयं कक्षे प्रविष्टवान् सो व्हाट आई मीन टू से इज दैट टीचर एंटर्स द क्लासरूम एंटर्ड ऑलरेडी एंटर्ड प्रविष्टवान् एंटर्ड यस सॉरी एंटर्ड then it should be kakshaah not kaksha vidya vibhakti
Sandhya Bhagini Kim? No, I was just going to say if it is entered, it is the past tense, right? Yes. Pravishtavan is okay. Pravishtavan. Shikshakaha. So, Sudhira Mahodayasya Vakyamasti. Shikshakaha. Shala Kim? Shala? Shala? Shala. Shalayam. Shalayam. Kakshe. Okay. Pravishtavan. Should be Kakshakam Pravishtavan. Kim Suresh Mahoday? Kakshakam Pravishtavan. Shalayam is okay. Shalayaha, you know, Shalayaha is better. Shalayaha. Kaksha. Kim Kaksha, Ditya? Kaksham. Kaksham. Shikshakaha Shalayaha Kaksham Pravishtavan. Because Pravesha, Pravesha Dhatu, Tatra, Ditya. Tatha Gachatyasthi, Tatha, Ditya. Kaksham Prashtavan. Okay. Agrima Vakyam? Sarve Chhatraha Uttishtantu. Uttishtanti. So that's Samyakasti. Okay. Samaptani Vakyani? Itopisanti? Both Kala. Do you have any more? Sudhiraha. Yeah, both Kala is there. Both Kala. Sudhiraha hya karelyam gatvan. Okay. Bahu samichino. Sudhiraha hya karelyam gatvan. Gatvan. Tada tasya gruhe samite eka mitra bharat drishtvan. Yeah. Tada saha tada कार्यालय गृहस्य समीपे हां गृह गृह समीपे विल नॉट बी राइट गृहस्य समीपे ओके गृहस्य समीपे एक मित्रः भरतः दृष्टवान् कः दृष्टवान् मित्र किं दृष्टवान् मित्र दृष्टवान कहा दृष्टवान सुधीरा गृहस्य समीपे मित्र दृष्टवान नो हु सॉ होम I mean Sudhir. Sudhir saw his friend, Bharat. So maybe I mean this is a Karyalayam Gatam. So I was confused because he has already gone to Karyalayam. So Gruhasya Gatam Pashyati. Okay, maybe that order would have been wrong. No, that's fine. Vakyam sammyak asti. So, saha, saha, gruhasya samipe, drishtavan. Kim? Mitram. Mitraha na bhavati. Mitram. Mitram bharatam drishtavan. Not mitraha. Mitra. Mitram is napunsakalinga shabda. Right. And here this will not be Pratma, Mitra? No. Whether it is Pratama or Ditya, it is Mitram only. With Napunsakalingam. Okay. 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 Mitram Bharatam Drishtavan. We can say Eka Mitram. Will it be right to say? Samipe, Grosha Samipe, Eka Mitram? Ekam Mitram. Ekam Mitram. Ekam, okay. It will take the same verb. Okay. Ekam. Shall I read the last one? Yeah. Eva tau karelyam gachataha samay apta saptavan. Tau karelyam gachataha
गच्छतः समय आप्तः सप्तवान् न अवगतम् किमस्ति समयः समय आप्तः सप्तवान् व्हाट आई मीन टू से इज दैट दे रीच्ड ऑन टाइम दे वर एबल टू रीच ऑन टाइम प्राप्तवान् नो सर समय आप्तः आ आकारंत आप्त सप्तवान दे रीच्ड आप्तवान आप्त सप्तवान दे वर एबल टू रीच ऑन टाइम दे रीच्ड ऑन टाइम सप्तवान यस सप्तवान सर लाइक द शक्त यस सर सप्तवान समये प्राप्तुं शक्तवान् प्राप्तुं और आप्तुं बोथ आर सेम प्राप्तुं नहीं आप्तुं आ आ बोथ आर सेम आई एम सेइंग बोथ आर सेम यू कैन यूज आप्तुं ओह इज इट ओके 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 समये प्राप्तुं शक्तवान् द्विवचनमस्ति चेत् शक्तवान् किं भवति तौ कार्यालयं गच्छतः तत्र समये प्राप्तुं द्विवचनम् इति शक्तवान् तु एकवचनम् अस्ति द्विवचनरूपं किं भवति कोष्टके नास्ति परन्तु वयं जानीमः शक्तवन्तः बहुवचनं शक्तवन्तः द्विवचनं शक्तवन्तौ ओके शक्तवन्तौ शक्तवन्तौ ओके सो बिकॉज़ हियर देयर आर टू पीपल आर देयर सो इन दैट वी हैव टू यूज द द्विवचन ओके लाइक शक्तवन्तौ ओके ओके सर राइट I am online now. You want to read? I am online now. Yeah. I am Patitam Ichyate Mahoday. Can I read my sentences? Yeah. Krupaya Patato. दुग्धात् शर्करेण मिलित्वा तद् मधुरं भवति दुग्धात् शर्करेण मिलित्वा तद् मधुरं भवति वाय् इस् इट् दुग्धात् Okay, next sentence. We will talk about that later. Okay, next one. Tat madhuram bhavati. Yeah, madhuram bhavati. Okay. Agrima vakyam. Whether it should be dugdham? Dugdham. दुग्धं शर्करेण मिलित्वा मधुरं भवति शर्करेण मिलित्वा मधुरं भवति या देयर इज सम वी नीड टू फिक्स इट लेटर बट बिकॉज़ यू ट्राई टू मेक इट सम लिटिल बिट डिफिकल्ट ओके नेक्स्ट वन समाप्तम Next? Yeah, next one. Asha Patham Patati. Asha Patham Patati. Okay. Next one. Aham Pratah Upavane Gacchami. Upavanam Gacchami. Upavane, it should be Upavanam. Yeah, Upavanam. Okay. Mata Yah Devalaye Gatavati.
बहु उत्तम केवल देवालय गतवती देवालय महाता माला सुंदर गीत गीतवती बहु उत्तम ओके समाप्तम थ्री प्लस टू Okay, what is the next? Done? Now there. You can next karta mode there. Are you there? Yes. Yeah. I try to use భూతకాలాన్ని పద భూతకాల పదాన్ని అస్తు అద్య అహం దినస్య పూర్వ పాంచ్ వాదనె ఉత్తిష్టవాన్ సో వై వి ఆర్ నాట్ స్టడీ వి విల్ స్టడీ దిస్ వాదన అండ్ ఓకే నెక్స్ట్ వీక్ ఓకే స్నానాది కార్యాణి కృతవాన్ नानादि कार्याणि कृतवान् उत्तमम् अनन्तरं प्रार्थनं कर्तुम् उपविशवान् उपविष्टवान् उपविष्टवान् अनन्तरं प्रार्थनं कर्तुम् उपविष्टवान् ओके उत्तमं प्रार्थनं कृत्वा काफी पीतवान् Again, I used the sentence vadane. Nava vadane aham pradahara khadidavan. Nava vadane aham pradahara khadidavan. Pradahara kim abhat? Pradahara breakfast, sir. किं कृतवान् पुनः वदतु एकं नववादने अहं प्रातःहारं खादितवान् लास्ट् सेण्टेन्स् दशवादने अहं शाकां क्रीणितुं विपणीं गतवान् शाकं शाकाम शाकाम और शाकम शाकम नपुंसक शाकम क्रीणितुम नॉट क्रीणितुम क्रीणितुम ओके सो विपणीं गतवान् ओके स्वामी भगिने सहायं करोतु आम महोदय क्रीणातुम Is it Kreenatum? No. Sandhya Bhagini. Nadranami Mahodai. No, that's it. So, anybody? Koshtakastikam? Astipra, huh? క్రీ సన్ క్రేతుం త్వాస్తి చేత్ క్రీత్వా క్రేతుం ఓకే క్రీతుం క్రేతుం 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 ఓకే నెక్స్ట్ విపణిం గతవాన్ ఓకే విపణిం గతవాన్
ओके अग्रे समाप्तम महोदय आई फिनिश सर समाप्तम हो गए समाप्तम समाप्तम लक्ष्मीकांत महोदय समाप्तानि सर्वाणि वाक्यानि आई हैव रेड न दुग्धम शर्करा आई हैव रेड सेंटेंस दुग्ध शर्करा हाँ दुग्धम शर्करा मिलित्वा तत् मधुरं भवति फर्स्ट हाँ दैट इज ओके व्हाट यू वांट टू से फर्स्ट इज लाइक शर्करा शर्करायाम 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 यथा लता अस्ति लतायाम यथा उमायाम शर्करायाम दुग्धम दुग्धम शर्करायाम मिलित्वा किं भवति मधुरं भवति तत् मधुरं भवति मधुरं भवति किं मधुरं भवति दुग्धं मधुरं भवति और दुग्धम आई यूज तत् और दुग्धम instead of repeating I use tat tat dugdham sharkarayam militva tat madhuram bhavati tat madhuram okay tat madhuram okay samichan that also correct tat madhuram bhavati ashta patam patati yeah aham pratah upavanam gacchami माता यह देवालयम गतवती यस बहुत उत्तम माला सुंदरम गीतम गीतवती गीतवती हां वेरी गुड या सो व्हाट डू वी डू टुडे your choice are you interested in bhavishyat kala or interested in panchavadana navadana today sir we will finish bhavishya kala because present tense and past tense is over now I think it is logic to go to bhavishya kala this time to go to future yes okay but before that let's stuck in bhuta kala still so let's finish bhuta kala unless you want to take a detour little bit back with the sankhya panchavadane divadane okay how to read the clock but we'll do the clock little bit later but so little bit remaining in the bhutakala bhutakale kinchit parishishta visayah asti सो भूतकाल रूपं द्वयम् अस्ति इति वयं जानीमः इदानीं कथम् एकः अस्ति अपठत् इति अस्ति अपठत् एण्ड् पठितवान् इति कृदन्तभूतकालरूपं कृदन्तभूतकालम् इस् अगेन् रिमेम्बर् दिस् आल्वेस् पठितवान् that bhuta kala is with respect to the actual other asti asit bhavishyati with respect to that that is the real meaning but for now let's assume that patitavan is actually bhuta kala roopam asti apatat is one apatitavan is one so similarly abhavat is also one we have seen that Now there is a third kind of bhutakala which we are supposed to cover in this course which is called udaharanam let's see if we get an example here So who wants to read? I'm going to share another katha.
Jasre, you want to read? You can read that. You can read? Okay. So start with the title. Shirshika asti kathayaha shirshika. Upari. There are two characters. Maybe somebody else is writing. Yeah, there are two characters. Somebody else. Ashoka bhavati Sureshaha. Lata ka bhavati? Lata patram? Kasya bhavati? I will read the Lata character. Sudhir Modaya? Okay. Bhutakali Sma. Lati Yaha Chakrayani Bhavati Aham Krishnavan. Bhavati Putra Gachati Sma. Ashok Ya Aham Prani Sangralayam Gatvati. Lati Bhavati Tatra Kim Krishnavati. Tatra Aneke Paswa Asan. Ekaha Gajaha Mandam Chalati Sma. Sa Ipshu Dandam Khadati Sma. Vanaraha Rukshesu Kridanti Sma. So, So, Bhutakale Sma iti Pathasya Vishayaha. Bhutakale Yathavayam Patitavantaha Kimasti Kratanta Bhutakala Rupam Anyat Kriyapada Bhutakala Rupam iti Idanim Bhutakale Sma iti api iti Vishesha Vishayasti Sma iti Sma Asyarthaka Prathama Vakyamasti Ashoka Ashoka Vadati Late Yaha Chakrayane Vahanam Vahane Bhavatim Aham Drishtavan So Asya प्रथम वाक्यस्य अर्थ तो सर्वैः विदितः एव प्रायः सो एवरीबॉडी नोस अवगत अतः लते यः वाहने भवति महं दृष्टवान् इधर इधर क्वेश्चन प्रश्न चेत् पृच्छतु प्रथम वाक्यम् इधर नो क्वेश्चन लते यः चक्रयाने वाहने भवति महं दृष्टवान् ओके भवति कुत्र गच्छति स्म इति प्रश्नः प्रश्नं करोति अशोकः लते भवति कुत्र गच्छति स्म हियर यस्टरडे यः चक्रयाने भवति अहं दृष्टवान् आई सॉ यू यस्टरडे नाउ प्रश्नः अस्ति भवति कुत्र गच्छति स्म सो सो इफ इफ ही वांट्स टू आस्क हियर भवति कुत्र गच्छति स्म सो इफ ही Because this is already in Bhutakala, right? This is Bhutakala. I saw you yesterday. So he wants to ask, he wants to say, Bhavati Kutra Gacchati Sma, Bhavati Kutra Gatavati. He could have asked, Bhavati Kutra Gatavati, right? That was one question. That means, where had you been? Bhavati Kutra Gatavati. And instead, Atra Vakyamasti Bhavati Kutra Gacchati Sma. Means where you going? Just like where you going? So this is another kind of another form of Bhutakala, right? It's referring to past tense, what happened in the past, but it used to happen or it was happening. In that sense, this kind of form is used. This kind of sentence. So this is simpler actually to use. Bhavati Kutra Gacchati. Itattu Vartamana Kala Rupamem Asti. Gacchati. Anantaram Sma Iti Yojanam Bhavati Anantaram. Sma. Just Sma. So that is why Bhuta Kale Sma. So what does it denote? Sma? Sma, when we add this Sma. In Marathi is it? Tu kuthe geli hutis? No, I don't know. I don't want to explain. I really don't know about it. So, Bhavati kutra gacchati sma. So, gacchati. Hmm.
So sma, sorry, so sma, when we, when it is attached to vartamana kala rupam, this is this, that, then the sentence changes to bhuta kala. Sudhir Mahoday. Yes sir. So when we add sma, then the whole sentence changes to bhuta kala rupam, but it is a slightly different sense. Yeah. That means the question is, where were you going? Yes, where were you going? Bhavati past continuous. Yeah, something like that, past continuous. Bhavati, so for example, heha panchavadane aham pustakam pathami sma. Like that, for example, we can use aham. Yeah, pustakam pathami sma. So I was reading. Yeah? Okay. The book. Okay. So, but the main this gacchati, pathami, these all forms will remain in vartamana kala rupam. Pathami, patate, simple vartamana kala rupam. Then you just add sma to it. Okay. Aham mama balya kale sanskritam pathami sma. I used to read. I was reading. I used to read. So idaniyam second sentence. Dvitiyam vakyam asti atra lata ashoka hya aham prani sangrahalayam gatavati. So that means she had been there. She went. Ashoka, yaha aham prani sangrahalayam gatavati. Anantaram kim bhavati? Ashoka. Prani sangrahalayam, prani means what? Prani? Zoo. Prani is animal. Okay. Ashoka. Late bhavati tatra kim drushtavati. So these are all what we have simple, the past tense, bhutakala rupani santi, the krutanta rupani. Anantaram lata vadati tatra aneke pashavaha asan ekaha gajaha mandam chalati sma. So idanim tasya smarane agachati kim kim tatra sa drushtavati kim kim tatra abhavatiti. So lata avadati. Tatra aneke pashavaha asan. Pashavaha mrugaha. Aneke mrugaha asan. Ekaha gajaha mandam chalati sma. So it was walking slowly. Saha ikshudandam. Ikshudandam kim? Pashavaha means? Pashavaha mrugaha. Sir, mrugaha. Praninaha. Mrugaha. Jantavaha. Tatra aneke pashavaha asan. Ekaha gajaha mandam chalatisma, right? Mandam shigram we have studied, right? Mandam shigram uchaihi shanehi. Abhyasa jata purvam. Purmaha mandam chalati. Ashwaha shigram bhavati. Yes or no? Yes, Mahogaya. Smaranyasti, dhanyavada. Saha, ikshudandam. Ityuktakim, ikshudandam khadati sma. What is ikshudandam? Sayo prashna. Ikshu? Sugar cane. Sugar cane. Sugar cane. Okay. Saha, ikshudandam. Khadati sma, anantaram kim bhavati sma, vanaraha rukshesu kridanti sma, kridam kurvanti sma, vanaraha. Agre, Suresh Mahode, agre patat. Tatra simhaha api ahi kim. Lata. Tatra
तत्र सिंह अपि आसीत् सः उन्नयः गर्जति स्म उच्चैः ओ उच्चैः सः उच्चैः गर्जति स्म सुधीर महोदय पुनः वदतु वाक्यं सः तत्र सः उच्चैः गर्जति उच्चारणं सम्यक् भवतु नाट् उच्चैः विसर्गस्य उच्चारणं कथम् लौड्लि न न उच्चारणं तस्य लौड्लि तु अस्ति उच्चैः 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 सः उच्चैः गर्जति स्म न केवलं सिंह व्याघ्रः हरिणः उष्ट्रा शृग्ला चित्रकः अपि आसन् हरिणः किं करोति प्रश्नः अस्ति चेत् पृच्छतु सिंहः नाना मृगाः सन्ति नाना जन्तवः तत्र व्याघ्रः अस्ति सिंहः अस्ति सः उच्चैः किं करोति स्म गर्जति स्म उच्चैः गर्जति स्म न केवलं सिंहः शृगालः शृगाल इस् अ फाक्स् व्याघ्रः हरिणाः उष्ट्राः शृगालाः चित्रकः चित्रक वट् इस् चित्रक चित्रक इस् दट् वट् इस् दट् स्पाटेड् एनिमल् डियर् नो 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 चिता चिता जिराफ् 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 नाट् जिराफ् चिता लेपर्ड् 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 ओके नेक्स्ट् अशोकः हरिणाः किं कुर्वन्ति स्म उष्ट्राः किं कुर्वन्ति स्म न न कुर्वन्ति कुर्वन्ति न कुर्वन्ति स्म कुर्वन्ति स्म हरिणा तृणं खादन्ति स्म उष्ट्राः जलं पिबन्ति स्म किं कदा दृष्टवती तत्र किं कुर्वन्ति स्म अत्र प्रश्नः अशोकः प्रश्नं करोति किं खगान् अपि दृष्टवती तत्र लैक् दट् किं खगान् अपि दृष्टवती तत्र डिड् यु आल्सो सी दिस् बर्ड्स् किं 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 खगान् अपि दृष्टवती तत्र ते किं कुर्वन्ति स्म लता खगान् अपि दृष्टवती ते वृक्षाणां शाखासु कूजन्ति स्म शाखासु मीन्स् वाट् शाखासु द ब्रञ्च् शाखासु विभक्तिः का सप्तमी हा सप्तमी बहुवचनम् ते वृक्षाणां शाखासु शाखासु उपविश्य तत्र उपविश्य कूजन्ति स्म तत्र उपविष्टवन्तः खगाः तत्र उपविश्य किं कुर्वन्ति स्म कूजन्ति स्म कूजन्ति इत्युक्ते किं शब्दं चिर्पिङ्ग् शब्दं कुर्वन्ति स्म कूजन्ति शब्दं चिर्पिङ्ग् शब्दः एव अनन्तरम् अशोकः सुन्दरम् अहम् अपि श्वः तत्र गच्छामि श्वः तत्र गच्छामि अत्र गच्छामि इति वर्तमानकाले अस्ति तदपि सम्यक् एव इदानीं भविष्यत्कालरूपस्य अस्माकं पठनं नासीत् इदानीम् अभ्यासः न जातः तत्र तदपि पठामः श्वः इस् टुमारो अहमपि श्वः तत्र गच्छामि ओके
So sma is used like this, simple. Any question? Sir, gachami is present tense, but he is using as a bodhakal, bhavishakal. Yeah. Tomorrow. Yeah. Tomorrow, when we use tomorrow, can we use gachami? Yeah. So, I am going there tomorrow. Yeah, so it's okay. We also use, right? We also use it on our own languages. That's fine. So technically, you should use bhavishyat kala because it is shvaha, but we use it. Tatra doshaha ati nasti. Aham api shvaha tatra gacchami. So any question on this sma? I think sma is clear now. Sma is clear? Yes. So लक्ष्मीकांत महोदय उपवनं गतवान् इति भवतः वाक्यमासीत् अद्य अहं प्रातःकाले उपवनं गतवान् उपवने किम् आसीत् उपवने वृक्षम् अस्ति वृक्षम् अस्ति वृक्षं किं वृक्षे किम् आसीत् आम्रफलवृक्षम् अस्ति जाम्बूलवृक्षम् अस्ति अस्तु धन्यवादः सुधीरमहोदय कार्यालयं गतवान् मित्रेण सह कार्यालयं भरतः इति मित्रमासीत् तेन सह कार्यालयं गतवान् कार्यालये किं भवति स्म कार्यालयं कार्यालये किं भवति स्म वाट् वास् हेप्निङ्ग् इन् युवर् आफीस् वाट् वास् हेप्निङ्ग् कार्यालये किं भवति स्म कार्यालयं कार्यं करोमि कार्यं करोमि बट् कार्यालये अन्यत् किं भवति स्म वाट् एल्स् वास् हेप्निङ्ग् कार्यालये किं भवति स्म आर् वास् इट् अ फेक् न्यूस् कार्यालये सर्वलोकाना कार्यं करोति कार्यं पुनः वदतु कार्यालय सर्वलोकाना कार्यं करोति कार्यालये सर्वे जनाः कार्यं कुर्वन्ति स्म if you want to say they were doing kurvanti sma if you want to just say present tense vartamana kala kurvanti karyam kurvanti kurvanti sma if you just attach sma they were doing okay yeah sir can we use sma after asti tasya artha tatha artha kim tatha after asti can we use sma that is a good question that I have not seen it like that but what do you want to say with asti tatra aneka kagam asti sma asti kagaha asti sma So you want to say they used to live there? There were many birds also. So there were. They were not doing anything, right? They were just there. Okay. So that will be just like a simple bhutakala. So they were not doing any action there.
only for action will tatra khagaha abhavan bahava khagaha abhavan so if you want to say if you say bhavanti sma tatra bhavanti sma they used to be there bhavanti sma they used to be there tatra khagaha bhavanti sma it is not okay. they were there it is just abhavan right or asan tatra khagaha asan they were just there okay So if the action used to happen, then we use we attach sma there. Yes, correct. Okay, next one. So going back to bhavishyat kala. Bhavishyat kala. भविष्यत्काल रूपाणि अपि सरलानि सरलानि एव तथा सिंपल तथा पठिष्यति अत्र पठिष्यत पठिष्यति पठिष्यतः पठिष्यन्ति मध्यमपुरुष पठिष्यसि पठिष्यतः पठिष्यतः उत्तम वर्ष पठिष्यामि पठिष्यामः पठिष्यामः अगेन दिस मध्यम पुरुष रूपस्य अत्र अभ्यासः न भवति बिकॉज किमर्थम बिकॉज वी कैन यूज प्रथम पुरुष विद भवान वी आर नॉट स्टडिंग इन दिस कोर्स इन दिस फर्स्ट लेवल वी आर नॉट स्टडिंग दिस त्वम So only with tvam, yuvam, yuyam, we can use madhyama purusha. So we'll just skip it. Prathama purusha rupam, for you, we can use bhavan and bhavati in pullingam and strilingam. Just we can use prathama purusha. So prathama purusha rupam asti pathishyati ekavachanam, pathishyataha dvivachanam, pathishyanti bahuvachanam. So like bhavati iti pathati iti vartamana kala rupam ekavachane prathama purusha pathataha iti dvivachana rupam asti prathama purusha rupam bahuvachana rupam asti vartamana kala patanti so you can compare here so pat भविष्यत काल रूपम भवति पठिष्यति एंड पठिष्यतः पठिष्यन्ति सो एट लीस्ट समान समान मीन्स नॉट इक्वल सिमिलर सो इट इज नॉट वेरी डिफिकल्ट पठति इन वर्तमान काल भविष्यत काल रूपम अस्ति पठिष्यति पठतः बिकम पठिष्यतः पठन्ति बिकम्स पठिष्यन्ति सिमिलरली हियर उत्तम पुरुष पठामि वाज देयर पठामि अत्र किम् अस्ति पठिष्यामि अनन्तरं द्विवचनम् आसीत् पठावः वर्तमानकाल अत्र पठिष्यावः अनन्तरं पठामः वर्तमानकालरूपम् अत्र पठिष्यामः अन्येषाम् अपि
धातूनां ये अस्माभिः पठिताः सन्ति एतावता समानरूपाणि भवन्ति यथा गच्छामि अस्ति चेत् किं भवति गच्छामि इज़ अ लिटल बिट डिफरेंट गच्छामि विल लुक लिटल बेटर सो पठिष्यति सो सिमिलर टू पठिष्यति लेट्स से व्हाट इज़ अदर वन ऑन द लिस्ट हियर गच्छिष्यति नो नो नॉट गच्छिष्यामि विल से लेटर सो व्हाट इज़ अदर वन पिबति खादति खादति लेट्स से खादति खादति बिकम्स खादिष्यामि खादिष्यति खादिष्यतः खादिष्यन्ति खादिष्यामि खादिष्यावः खादिष्यामः खादिष्यामि उत्तमपुरुष खादिष्यति खादिष्यतः खादिष्यन्ति खादिष्यामि खादिष्यावः खादिष्यामः सो बहूनि रूपाणि सुलभानि सन्ति नाट् डिफिकल्ट् कठिनं नास्ति हावेवर् सम् आफ् द थिङ्ग्स् यु शुड् रिमेम्बर् इट् नौ अदर् सिम्पल् वन्स् यु केन् सी अर् पूजितवन्तः सो पूजयति इस् द पूजयति वर्तमानकालरूपमस्ति पूजयति रैट् देन् पूजयन्ति इस् वर्तमानकाल सिमिलर्ली भविष्यत्काल किं भवति अत्र पूजयिष्यति पूजयिष्यन्ति देन् पूजयिष्यामि पूजयिष्यामः द्विवचनं किं भी पूजयिष्यावः पूजयिष्यति पूजयिष्यतः पूजयिष्यन्ति पूजयिष्यामि पूजयिष्यावः पूजयिष्यामः सो इफ् यु लुक् एट् दिस् आल् दीस् आर् सिम्पल् इफ् यु लुक् हियर् पूजयिष्यति प्रेषयिष्यति प्रक्षालयिष्यति स्थापयिष्यति तर्जिष्यति सूचयिष्यति सो नौ And then here also, Svikarishyati, Karishyati, Shodishyati. So most of them are like you see here, Ishyati, Ishyati, Ishyati. But now there are some differences in some of them. So starting, let's say, Vridishyati, Bhavishyati is important one. Lekhishyati, Khadishyati, Melishyati, Hasishyati, Nindishyati, Dhavishyati, Patishyati. Now, Nayati is there. Now, Nayati, Vartamana, Kalarupamasti, Nayati. इदानीं भविष्यत्कालरूपं किं भवति अत्र नेष्यति नेष्यामि किं नेष्यामि नेष्यामि पुस्तकं नेष्यामि वस्त्रं नेष्यामि आनेष्यामि तथैव आनेष्यामि वदिष्यामि सिम्पल् स्मरिष्यति Now, gacchati is there. Now, here it becomes gamishyati. Gamishyati, gamishyatah, gamishyanti, gamishyami, gamishyavah, gamishyamah. So, here is, there is a change. Because the dhatu is gam. If you look at gam, like nam, dhatu here is gam. In the vartamana kala, rupam bhavati, gacchati. भविष्यत्कालरूपं भवति गमिष्यति सो दीस् थिङ्ग्स् सम् आफ् दीस् विल् चेञ्ज् लैक् इच्छति बिकम्स् एषिष्यति एषिष्यति एषिष्यतः एषिष्यन्ति एषिष्यामि एषिष्याव सिमिलर्लि उत्तिष्ठति इस् देयर् तिष्ठति वेनो तिष्ठति इफ् इस् ओन्ली तिष्ठति Is it on the list here? Tishthati. Yeah,
कृते अस्ति तिष्ठति सुलुख्य तिष्ठति तिष्ठति बिकम्स व्हाट इन द भविष्यत काल स्थास्यन्ति स्थास्यन्ति स्थास्यति स्थास्यन्ति स्थास्यामि स्थास्यावः Why again? Look at if you look at the root here. So, dhatu, mola dhatu, it will be easy. So here, stha. So there you are adding syati, just the syati there. Stha syati. Hasyata sthasyanti. Similarly, gum is also there. Gum is a dhatu. So there we are adding also syati. Syati iti yojanam bhavati. Now here, फॉर सम धातु केचन धातु तेषां किं भवति ई इति ऐड हियर ई ऐड भवति एंड दिस स चेंजेस टू श सो गमिष्यति फॉर सम धातु ई डजंट कम एंड द स स्टेज एज इट इज इट डजंट चेंज टू श लाइक यू आर स्टेइंग सेइंग इट सीइंग इट स्थास्यति स्थास्यतः स्थास्यन्ति स्थास्यामि स्थास्यावः स्थास्यामः सो गमिष्यति गमिष्यतः गमिष्यन्ति सो सर फॉर गमिष्यति गमिष्यतः गमिष्यन्ति यस ओके सो महोदय हियर आल्सो यच्छति विल बी सेम एज ददाति यस ओके ददाति भविष्यत्काल दास्यति दास्यति बिकॉज़ द धातु इज दा जस्ट ऐड स्यति भविष्यत्काल रूप इज एक्चुअली सिंपलर इफ यू लुक एट द धातु जस्ट ऐड स्यति बट सम ऑफ देम विल गेट ई इन बिटवीन सो वी नीड टू नो व्हिच वन सो देन फॉर नमति आल्सो इट विल बी नतः पीपी सो Natta is a little bit different. Different? Okay. Okay. Yeah, can somebody look up Dhatu Kosha if they have? What is Nama? Sir, for something like sing, the Dhatu is Om. Which one? The singing, to sing, last one. Ga, Gai. Dhatu is Gai. So will it be Gaishyati or it will be... No, there's a little change here. Gaishyati. Gaishyati. So here there are like, you see, So did anybody get Namadhatu? आम महोदय आई थिंक नमा इज नॉट सीन इट्स देयर ऑन पेज 98 नमा डू आई हैव व्हाट डू आई हैव टू लुक फ्यूचर जस्ट रीड देम जस्ट रीड ओके पी इज टू बाउ टू सैल्यूट टू साउंड प्री नमति व्हिच इज प्रेजेंट आई थिंक P.O.T. is Namet. Adnya. No, not that is the equivalent. Namet. Okay. Okay. I.M.P. that is Namatu, which is, yeah. I think imperfect. I.M.P.F. is Anamat. Then P.E.R.F. perfect, I think. Nanama or Nanama. Yeah, okay. Nenitha or okay. Okay. A or Anam Sisham. Okay, Oh, skip that. Okay. Future namsyati. Yeah.
Okay. Like this, right? Namsyati. Is my pronunciation correct? Namsyati. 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 Okay. Yata Sanskrita Mastata. Namsyati. Namsyati. This is the nam, that ma changes to anuswara. Okay. Namsyati. Namsyati. Okay. So here there is a typo here. Let me fix it. This is a, here there is a dhatu is aap, pra, aap, prap, prapnotu, prapnoti, tadvayam janimaha, idanim, prapsyati, prapsyanti, prapsyami, prapsyamaha. Pra iti upasarga. Pra is a prefix here. Okay. And vasya dhatu also is here. Vasati, this becomes vatsyati. Vatsyati. There are some changes here, but most of them remain like this. Patishyati, nartishyati, vidishyati, nindishyati, davishyati, but some of them are a little bit different. Okay. एकादशवादनम् मया जातः समाप्तः निवे एनी क्वेश्चन ऑन दिस भविष्यत्काल भविष्यत्काल इज नॉट अ कृदंत रूपम ओके दिस इज अ रियल भविष्यत्काल This is Bhavishyati Bhavishyataha. And also you see here, Shrunoti is there. Shru Dhatu, Shrunoti. This has become, where is that? Shroshyati. Shroshyati, Shroshyataha, Shroshanti. Shroshyami, Shroshyavaha, Shroshyamaha. Astu? Mahoday, regarding level 2, I think everybody would have got email from Swaroop Mahoday about change in date and time. Hang on. Yeah. Is there any question? Let me stop recording here. Okay.